तस्मिन् हस्तस्माकं जयन्तो अस्माकं वीरावतरे भन्तस्मान् विवाता अवता हुकं सिद्धपतिरो वयन्ते गणाप्रेः अभिप्रेः निर्दशोकेरन्दिरमित्रसन्दमावशिष्टपुरापत सर्वदेव ब्रह्मसमुसितगसामित्रं भवदस्मामिकाकृतंसिका देवानां मातं प्रगणा विश्वतिमतादृष्टं वरेकदं सर्वेणां पत्तिनं विजयन्तो अस्य जयन्ते मनसवर्धे अयं वेन सुतरित नमः स्वाय च वामनाय च नमो बृहते च वरीक्षयते च नमो वृद्धाय च वृद्धे नमो गृहाय प्रथमाय च आसवेता च उर्गाचा सन्नाय ज्येष्ठाय च गणेशाय च मूलन्याय च नमः स्वाध्याय च प्रतिष्ठाय च नमः जाम्याय संन्यासलोकाय च अवसन्नाय च उरुजाय कल्याय च वन्याय कक्षाय च कक्षाय च नमः सर्वाय।